संस्कृत भाषा शिक्षण में आप सबका हार्दिक स्वागत है। पूर्व पाठ में हम विशेषण और विशेष्य के बारे में जानकारी प्राप्त कर रहे थे। इस पाठ में भी उसी का अनुवर्तन करेंगे। नमो नमः। संस्कृत भाषा शिक्षणे भवतीनां हार्दं स्वागतम्। वयं पूर्वतन पाठे विशेषण विशेष्य भाव विषये अध्ययनं कृतवन्तः। तस्य किञ्चिदिव पुनस्मरणं कुर्मः। विशेषण विशेष्ययोः मध्ये लिङ्गसम्बन्धः अस्ति। विशेष्यस्य यत् लिङ्गं भवति तदेव लिङ्गं विशेषणस्यापि भवति। बालकः उत्तमः अस्ति। बालकः पुल्लिङ्गे, अतः उत्तम इत्यस्यापि पुल्लिङ्गे भवति रूपम्। बालिका इति विशेष्यं पदं स्त्रीलिङ्गे अस्ति, अतः एतस्य विशेषणमपि स्त्रीलिङ्गे एव भवेत्, अतः उत्तमा बालिका। फलम् उत्तमम् अस्ति। उत्तमं फलं। फलमिति नपुंसकलिङ्गे, अतः एतस्य विशेषणमपि उत्तममिति नपुंसकलिङ्गे भवति। एतावत् वयं जानीमः। एवमेव विशेषण विशेष्ययोः मध्ये वचन संबंधः अपि अस्ति। यथा बालकः उत्तमः। बालकः एकवचनं, तस्य विशेषणमस्ति उत्तमम् इति, अतः बालकः उत्तमः। उत्तमः इत्यपि एकवचने एव वक्तव्यं। ग्रन्थः श्रेष्ठः। ग्रन्थः इति एकवचने, अतः श्रेष्ठमित्यस्यापि एकवचने एव वक्तव्यम्, अतः ग्रन्थः श्रेष्ठः। एवमेव पत्रिका उत्तमा। पत्रिका एकवचने, अतः उत्तमा इत्यपि एकवचने वक्तव्यम्। सुन्दराणि पुष्पाणि। पुष्पाणि इति बहुवचने अस्ति, अतः तस्य विशेषणं यदस्ति उत्तमा इति, तस्यापि बहुवचने एव वक्तव्यम्। उत्तमानि पुष्पाणि, सुन्दराणि पुष्पाणि इत्यादीनि। एवं विशेषण विशेष्ययोः मध्ये लिङ्गसम्बन्धः यथा अस्ति तथैव वचनसम्बन्धः अपि अस्ति इति वयं ज्ञातवन्तः। इदानीं कानिचन विशेष्याणि अहं वदामि। भवत्यः विशेषणं योजयन्तु। कदाचित् अहम् एकवचने वदामि, कदाचित् द्विवचने वदामि, कदाचित् बहुवचने वदामि। भवत्यः एतत् मनसि निधाय विशेषणं योजयन्तु। विशेषणं पदमपि अहमेव ददामि। उत्तम इति शब्दं योजयन्तु। बालिकाः। उत्तमाः बालिकाः। पुष्पाणि। उत्तमानि पुष्पाणि। क्रीडाङ्गणम्। उत्तमं क्रीडाङ्गणम्। ग्रन्थाः। उत्तमाः ग्रन्थाः। द्वाराणि। उत्तमानि द्वाराणि। पुरुषाः। उत्तमाः पुरुषाः। वस्त्राणि। उत्तमानि वस्त्राणि। नेत्रे। उत्तमे नेत्रे। फलानि। उत्तमानि फलानि। बालिकाः। उत्तमाः बालिकाः। क्रीडाङ्गणानि। उत्तमानि क्रीडाङ्गणानि। सज्जनाः। उत्तमाः सज्जनाः। हस्तौ। उत्तमौ हस्तौ। पादौ। उत्तमौ पादौ। पत्रिकाः। उत्तमाः पत्रिकाः। पुत्रौ। उत्तमौ पुत्रौ। इदानीं विशेष्यस्य अनुगुणं विशेषणस्य वचनं योजयितुं ज्ञातवत्यः। इदानीम् एतादृशानि वाक्यानि भवत्यः एव वदन्तु। यथा सुन्दराणि पुष्पाणि, उन्नताः वृक्षाः, विशालानि क्रीडाङ्गणानि। एतादृशानि वाक्यानि भवत्यः एव वदन्ति वा? अस्तु, वदामः। भवती वदतु। पवित्रा संस्कृतिः। उत्तमम्। श्रेष्ठानि पुस्तकानि। उत्तमम्। उत्तमाः घटाः। उन्मत्ताः पुरुषाः। उन्नतं शिखरं। ज्येष्ठाः बालिकाः।
अनुपमे बालिके श्वेतानि भवनानि उत्तमौ अग्रजौ उत्तमं सुसंस्कृतानि गुरुकुलानि चतुरौ बालौ स्वच्छाः दन्ताः उत्तमं रुचिकराणि फलानि फलिताः केशाः बहु उत्तमम् एवं विशेषण विशेष्ययोर्मध्ये वचन संबंधः अस्ति इति भवत्यः ज्ञातवत्यः पूर्वं लिंग संबंधः ज्ञातः इदानीं वचन संबंधः ज्ञातः एवमेव विशेषण विशेष्ययोः मध्ये विभक्ति संबंधः अपि अस्ति इति भवत्यः ऊहितवत्यः स्युः सत्यम् अस्त्येव तस्य विशेषतः अभ्यासं कुर्मः ग्रन्थः अस्ति ग्रन्थः कथमस्ति ग्रन्थः उत्तमः अस्ति अहं कीदृशं ग्रन्थं पठामि अहम् उत्तमं ग्रन्थं पठामि पत्रिका अस्ति अहं कीदृशीं पत्रिकां पठामि अहम् उत्तमां पत्रिकां पठामि फलानि भवन्ति सा कीदृशानि फलानि इच्छति सा रुचिकराणि फलानि इच्छति एषा अस्ति एषा कीदृशानि वस्त्राणि धरति एषा मलिनानि वस्त्राणि धरति न अहं स्वच्छानि वस्त्राणि धरामि ओ समीचीनम् एषा स्वच्छानि वस्त्राणि धरति एवं विशेषण विशेष्ययोः मध्ये वचन संबंधः यथा अस्ति लिंग संबंधः यथा अस्ति तथैव विभक्ति संबंधः अपि अस्ति इति वयं ज्ञातवन्तः इदानीम् एतादृशं वाक्यद्वयं वदन्तु यथा आकर्षकः ग्रन्थः अस्ति अहम् आकर्षकं ग्रन्थं पठामि अन्यद् उदाहरणं ददामि रिक्तौ आसन्दौ स्तः अहं रिक्तौ आसन्दौ पार्श्वे स्थापयामि एतादृशानि वाक्यानि भवत्यः वदन्ति वा अस्तु वदामः वदन्तु सुन्दराः कण्ठहाराः सन्ति अहं सुन्दरान् कण्ठहारान् धरामि उत्तमं स्वच्छाः कटाः सन्ति स्वच्छान् कटाः आनयामि स्वच्छान् कटान् आनयामि वदतु स्वच्छान् कटान् आनयामि उत्तमम् आपणे सुन्दर्यः लेखन्यः सन्ति अहं सुन्दरीः लेखनीः क्रीणामि उत्तमम् उत्तमाः पत्रिकाः सन्ति अहम् उत्तमाः पत्रिकाः पठामि उत्तमम् दूरदर्शने उत्तमाः कार्यक्रमाः सन्ति अहम् उत्तमान् कार्यक्रमान् पश्यामि सुन्दरी पुत्तलिका अस्ति अहं सुन्दरीं पुत्तलिकां दर्शयामि सुन्दरौ बालकौ स्तः सा सुन्दरौ बालकौ आह्वयति अनेकाः भाषाः सन्ति अहम् अनेकाः भाषाः जानामि दीर्घाः मार्गाः सन्ति अहं दीर्घान् मार्गान् पश्यामि उत्तमम् मनोहरे चित्रे स्तः तौ मनोहरे चित्रे पश्यतः उत्तमम् तीक्ष्णौ कर्णौ स्तः अहं तीक्ष्णौ कर्णौ स्पृशामि उत्तमे बालिके स्तः अहम् उत्तमे बालिके आह्वयामि उत्तमम् उन्नताः पर्वताः सन्ति उन्नतान् पर्वतान् आरोहामि उन्नताः बालकाः सन्ति उन्नतान् बालकान् पश्यामि विशेषण विशेष्य के प्रयोग में तीसरा नियम यह है कि विशेष्य का प्रयोग जिस विभक्ति में किया जाता है उसी विभक्ति में विशेषण का भी प्रयोग करना चाहिए। जैसे श्रेष्ठम ग्रंथम पठामि, इस वाक्य में ग्रंथ शब्द विशेष्य है, इसका द्वितीया विभक्ति में प्रयोग किया गया है, इसीलिए विशेषण श्रेष्ठ शब्द का भी प्रयोग द्वितीया विभक्ति में ही करना चाहिए। एवं विशेषण विशेष्ययोः मध्ये विभक्ति संबंधः अस्ति। इदानीं वयं प्रथमा विभक्तौ द्वितीया विभक्तौ च उक्तवन्तः। एवमेव सप्तविभक्तयः सन्ति खलु,
सप्तसु अपि विभक्तिषु एवमेव उदाहरणानि वयं वदामः। एतेन अस्माकमेव सम्यक् अभ्यासः भवति। भवतीनां साहाय्यार्थम् एकं पत्रकं स्थापयामि। तद्दृष्ट्वा क्रमशः वाक्यानि वदन्तु। अस्तु वा? अस्तु, वदामः। अत्र सप्तानामपि विभक्तीनां रूपाणि सन्ति। एतेषां विशेषणानि योजनीयानि। यथा एकं शब्दम् अहं स्वीकरोमि, छात्रेण। मूर्खेण छात्रेण सह अहं संभाषणं न करोमि। छात्रे इति शब्दं स्वीकरोमि। बुद्धिमति छात्रे विशेषगुणाः भवन्ति। एवं विविधानि वाक्यानि भवत्यः वदन्तु। विविधाः विभक्तीः उपयुज्य वाक्यानि वदन्तु। वदन्ति वा? अस्तु, वदामः। भवती वदतु। सः उत्तमः छात्रः। उत्तमम्। हे कुशलः छात्र आगच्छतु। हे कुशल छात्र आगच्छतु। हे कुशला छात्र आगच्छतु। अहं निपुणं छात्रम् इच्छामि। अहं क्रियाशीलेन छात्रेण सह पठामि। उत्तमम्। उद्धताय छात्राय चपेटिकां ददामि। अहं निपुणात् छात्रात् ग्रन्थं स्वीकरोमि। मूर्खस्य छात्रस्य मैत्रीं न करोमि। उत्तमम्। एकस्य एव शब्दस्य विविधानि विशेषणानि योजितवत्यः। इदानीम् अन्यं विधम् अभ्यासं कुर्मः। विभिन्नाः शब्दाः भवन्ति, विभिन्नाः विभक्तयः भवन्ति। तादृशानि वाक्यानि वदन्तु। भवती वदतु। साधोः पुरुषस्य सेवां करोमि। श्रमशीलान् कर्मकरान् पश्यामि। उत्तमम्। अहं सुसंस्कृतं जनं नमस्करोमि। आपणिकेन सह ग्राहकः सम्भाषणं करोति। कृपणात् बालकात् अहं किमपि न इच्छामि। उत्तमम्। मूढस्य बालकस्य नाम राजेशः। विचित्रे प्रपञ्चे अहं जीवामि। एतस्य उपयोगं कृत्वा अहमेव वाक्यानि वदामि। राधा, सुन्दरी राधा मां पश्यति। हे मूर्खे राधे मां न पश्यतु। मूर्खां राधां अहं तर्जयामि। बुद्धिमत्या राधया सह बुद्धिमान् संभाषणं करोति। सुन्दर्यै राधायै कृष्णः पुष्पं ददाति। एवमेव विविधासु विभक्तिषु रूपाणि भवन्ति। विशेषणस्य योजनं विशेष्यस्य विभक्त्यनुगुणं करणीयं। ज्ञातवत्यः इति अहं मन्ये। ज्ञातवत्यः खलु? ज्ञातवत्यः। विशेषण और विशेष्य में विशेष्य का ही प्रधानता होती है और उसके अनुसार ही विशेषण में परिवर्तन होता है। जैसे उत्तमान् बालकान् अहं न तर्जयामि। समीचीनाभिः मालाभिः अलङ्कारं करोमि। सातों विभक्तियों में भी इनका अभ्यास हमने अब तक किया। अत्र पश्यन्तु। अत्र विशेषणम् अस्ति, अत्र विशेष्याणि सन्ति। विशेष्याणि विविधासु विभक्तिषु सन्ति। भवत्यः एतद् दृष्ट्वा वाक्यानि वदन्तु। भवती वदतु। उत्तमान् बालकान् अहं न तर्जयामि। उत्तमाः लेखन्यः सन्ति। उत्तमम्। उत्तमेषु जनेषु सद्गुणाः भवन्ति। उत्तमम्। उत्तमानि गृहाणि जनाः क्रीणन्ति। बहु उत्तमम्। उत्तमे पुस्तके उत्तमाः विचाराः सन्ति। अहम् उत्तमात् नगरात् आगतवती। उत्तमं कथां वदामि। उत्तमां कथां वदामि। वदतु। उत्तमां कथां वदामि। समीचीनाभिः मालाभिः अलङ्कारं करोमि। समीचीनेषु ग्रामेषु सञ्चरामि। उच्चैः वदतु। समीचीनेषु ग्रामेषु सञ्चरामि।
उत्तमम्। समीचीनया कुञ्चिकया अहं तालम् उद्घाटयामि। समीचीनैः कार्यैः जनाः सन्तुष्टाः भवन्ति। सन्तुष्टाः भवन्ति, उत्तमं। भवती वदतु। समीचीनेन वर्णेन चित्रं चित्रयामि। उत्तमम्। समीचीनानि वाक्यानि वदामि। पुनः वदतु। समीचीनानि वाक्यानि वदामि। उत्तमम्। समीचीनेषु हृदयेषु सद्भावाः भवन्ति। बहु सुन्दरं। विशेषण विशेष्य भाव विषये एतावत् पर्यन्तं यत् पठितवन्तः तस्य सारांशः एकस्मिन् श्लोके उल्लिखितः अस्ति। लिङ्गसम्बन्धः विशेषणविशेष्ययोः, वचनसम्बन्धः विशेषणविशेष्ययोः, विभक्तिसम्बन्धः विशेषणविशेष्ययोः सम्यक् एकत्र उल्लिखितः अस्ति। एतत् अहं पाठयामि, वदन्तु। यल्लिङ्गं यद्वचनं या च विभक्तिः, यल्लिङ्गं यद्वचनं या च विभक्तिः, विशेष्यस्य विशेष्यस्य तल्लिङ्गं तद्वचनं सा च विभक्तिः, तल्लिङ्गं तद्वचनं सा च विभक्तिः, विशेषणस्यापि। विशेषणस्यापि। पुनः वदामः। यल्लिङ्गं यद्वचनं या च विभक्तिः, यल्लिङ्गं यद्वचनं या च विभक्तिः, विशेष्यस्य विशेष्यस्य तल्लिङ्गं तद्वचनं सा च विभक्तिः, तल्लिङ्गं तद्वचनं सा च विभक्तिः, विशेषणस्यापि। विशेषणस्यापि। श्लोकः अत्यन्तं सरलः अस्ति, तथापि किञ्चिदिव विवृणोमि। यत् लिङ्गं यत् वचनं या च विभक्तिः विशेष्यस्य, विशेष्यस्य लिङ्गं वचनं विभक्तिः इति भवति। विशेष्यस्य यत् लिङ्गं यत् वचनं या विभक्तिः भवति तदेव लिङ्गं तदेव वचनं सा एव विभक्तिः विशेषणस्यापि भवति इत्यर्थः। श्लोकस्य अर्थः ज्ञातः इति मन्ये। एवं सारांशः अत्युत्तमतया एकत्र संगृहीतः अस्ति। विशेषण विशेष्य के प्रयोग के संदर्भ में यह श्लोक स्मरणीय है। सुजीर्णमन्नं सुविचक्षणसुतः सुशासिता स्त्री नृपतिः सुसेवितः। सुजीर्णमन्नं सुविचक्षणसुतः सुशासिता स्त्री नृपतिः सुसेवितः। सुचिन्त्य चोक्तं सुविचार्य यत्कृतं, सुचिन्त्य चोक्तं सुविचार्य यत्कृतं। सुदीर्घकालेऽपि न याति विक्रियां, सुदीर्घकालेऽपि न याति विक्रियां। सुजीर्णमन्नं सुविचक्षणसुतः सुशासिता स्त्री नृपतिः सुसेवितः। सुचिन्त्य चोक्तं सुविचार्य यत्कृतं, सुदीर्घकालेऽपि न याति विक्रियां, सुदीर्घकालेऽपि न याति विक्रियां। सुभाषित का अर्थ। सुपाच्य भोजन, बुद्धिमान पुत्र, सुशासिता नारी, अच्छे तरह सेवित नृपति, सोचकर कहा गया वचन और विचार पूर्वक किया गया कार्य दीर्घ काल तक भी विकृत नहीं होता है। इदानीम् एकां कथां श्रावयामि।
सावधानेन शृण्वन्तु। एकदा श्रीकृष्णः बलरामः सात्यकिः च वनविहारार्थं गतवन्तः। वनविहारसमये कालः महान् अतीतः, तैः न ज्ञात एव। अतः रात्रिः यदा सञ्जाता ते चिन्तितवन्तः अद्य रात्रौ वने एव वसामः इति। तत्र ते अन्यदपि चिन्तितवन्तः। त्रिषु एकः एकस्मिन् प्रहरे जागरितः तिष्ठेत्, तदा अन्याभ्यां द्वाभ्यां निद्रां कर्तुं शक्यते इति। तदनुगुणम् आरम्भे सात्यकिः जागरितः स्थितवान्। रात्रिकाले कश्चन पिशाचः वृक्षतः अवतीर्य सात्यकेः पुरतः प्रत्यक्षः जातः। सः पिशाचः कटुवचनानि उक्तवान्। तच्छ्रुत्वा सात्यकेः कोपः आगतः। सः अपि कटुवचनानि उक्तवान्। तदा पिशाचः पादाघातम् आरब्धवान्। एषः अपि कोपेन पादाघातम् आरब्धवान्, परन्तु पिशाचस्य बलम् अधिकम् आसीत्। एषः व्रणितः श्रान्तः जातः। श्रान्तः सन् सः प्रत्यागत्य शयनं कृतवान्। किमर्थम् उत्थापयामि अन्यान् इति चिन्तयन् सः स्वकार्यं समाप्य शयितवान्। तदा बलरामः उत्थितवान्। सः अपि जागरितः सन् रक्षणं कुर्वन् आसीत्। तदा पुनः पिशाचः प्रत्यक्षः जातः, कटुवचनानि उक्तवान्। तदा बलरामस्यापि कोपः आगतः। सः अपि कटुवचनैः तर्जितवान्। पिशाचः मुष्टिप्रहारं पादाघातं च आरब्धवान्। एषोपि मल्लयुद्धं कृतवान्, परन्तु बलरामः व्रणितः श्रान्तश्च। सः अपि स्वप्रहरकालं समाप्य विश्रान्त्यर्थं वृक्षस्य अधः आगत्य शयनं कृतवान्। द्वौ अपि वीरौ पराजयं प्राप्य शयनं कृतवन्तौ। तत्र पराजयस्य कारणम् एतदासीत्, द्वौ अपि यदा तर्जितवन्तौ तदा पिशाचस्य बलं तथा तथा वर्धते स्म। यथा यथा एतौ तर्जितवन्तौ, प्रहृतवन्तौ, ताडितवन्तौ, तथा तथा पिशाचस्य बलम् अधिकं जातं। पिशाचः बलिष्ठः जातः। एतदेव तयोः पराजये कारणम् आसीत्। तृतीयः पर्यायः श्रीकृष्णस्य। श्रीकृष्णः उत्थितवान्, रक्षणार्थम् उपविष्टवान्। पुनः पिशाचः प्रत्यक्षः जातः। सः मल्लयुद्धार्थं श्रीकृष्णम् आहूतवान्। श्रीकृष्णः अपि हसन् युद्धार्थं सज्जः जातः। सः वदति, भोः पिशाच, भवान् हास्यप्रियः इव भाति। मम आलस्यस्य निवारणार्थं, मम आनन्दार्थं च भवान् मल्लयुद्धार्थं माम् आह्वयन् अस्ति इति। श्रीकृष्णः मल्लयुद्धार्थं सिद्धः जातः। तदा एव पिशाचस्य बलं क्षीणं। तस्य शरीरमपि लघु जातं, संकुचत् गतं। यथा यथा श्रीकृष्णः ताडयितुम् आरब्धवान्, तस्य शरीरं संकुचत् गतम्। अन्ते सः पिशाचः झिल्लिका इव लघुशरीरः जातः। श्रीकृष्णः उत्तरीयस्य अञ्चलेन तं बद्धवान्, शयितवान् च। प्रातःकाले त्रयः अपि उत्थितवन्तः। सात्यकिः बलरामश्च स्वकथाम् उक्तवन्तौ। रात्रौ पिशाचः आगतवान्, बलिष्ठः युद्धं कृतवान्, परन्तु आवयोः एव पराजयः जातः इति उक्तवन्तौ श्रीकृष्णस्य समीपे। श्रीकृष्णः उक्तवान्, मम समीपेपि सः पिशाचः आगतवान्, परन्तु पश्यन्तु इदानीं तस्य स्थितिम् इति अञ्चलतः विमोच्य दर्शितवान्। लघु कीट इव अस्ति। कथमेतत् संवृत्तम् इति पृष्टवन्तौ। तदा श्रीकृष्णः उक्तवान्, एषः क्रोधपिशाचः। यदि वयं तर्जयामः तदा सः वर्धते।
यदि वयम् उपेक्षां कुर्मः तर्हि सः क्षीणः भवति, बलहीनः भवति। एवं सात्यकिः बलरामश्च क्रोधपिशाचस्य स्वभावं ज्ञातवन्तौ। कथायाः अर्थः ज्ञातः खलु? आम्, ज्ञातः। धन्यवादः। नमो नमः। नमो नमः। इसी के साथ अब यह पाठ समाप्त होता है। अगले पाठ में हम फिर मिलेंगे। तब तक के लिए धन्यवाद।